श्रीकृष्णदिव्यनामस्तोत्रम् ॐ श्रीकृष्णपरब्रह्मणे नमः ॐ श्रीकृष्णाय नमः ॐ ॐक्मिणीनाथाय नमः ॐ वसुदेवप्रियात्मजाय नमः ॐ देवकीगर्भसञ्जाताय नमः ॐ यशोदानन्दवर्धनाय नमः ॐ बलभद्रप्रियानुजाय नमः ॐ नन्दव्रजनार्चिताय नमः ॐ गोगोपगोपिकानादाय नमः ॐ संचराय नमः ॐ बर्हि पिञ्छावचूलाङ्गाय नमः ॐ पूतनागर्ववारकाय नमः ओ शकटासुरसंहर्त्रे नमः ॐ धेनुकासुरभञ्जनाय नमः ॐ गोगोपगोपिकालोलाय नमः ॐ वेणुनादविशारदाय नमः ॐ गोवर्धनाचलोद्धर्त्रे नमः ॐ इन्द्रादिदेवपूजिताय नमः ॐ यमुनावेगसंहारिणे नमः ॐ सर्पमर्दनाय नमः ॐ कंसचानोरसंहर्त्रे नमः ॐ शिशुपालगर्वभञ्जनाय नमः ॐ सत्यभामा समायुक्ताय नमः ॐ नरकार्णव नमः ॐ जाम्बवती समायुक्ताय नमः ॐ जाम्बवन्तपरिपूजिताय नमः ॐ विजयहृदयाधीशाय नमः ॐ गीताशास्त्रप्रबोधकाय नमः ॐ जगदेकविभवे नमः ॐ शम्भवे नमः ॐ जीवलोकगुरोर्गुरवे नमः ॐ अक्रूरोद्धवसंस्तुत्याय नमः ॐ द्रौपदीमानरक्षकाय नमः ॐ कुब्जाकृष्टाम्बरानन्दिने नमः ॐ मचिकुन्दप्रसादकाय नमः ॐ द्वारकानगराधीशाय नमः ॐ मधुरापुरपालकाय नमः ॐ हस्तिनापुरसञ्चारिणे नमः ॐ वृन्दावनसंसेविताय नमः